0.5 पे ले जाके। मंगलम भगवान विष्णु, मंगलम गरुड़ध्वज, मंगलम पुंडरीकाक्ष, मंगलाय तनो हरि। बड़ी हर्ष की बात है कि आज सोम प्रदोष के महापर्व पर देवधाम ने आप भक्तों के कल्याण हेतु, भगवान महामृत्युंजय के प्रसन्नता हेतु, भगवान महामृत्युंजय पर दूध दही, दूध दही घी मधु, घी मधु, गुलाब जल, गंगा जल, फूल की टोकरी, बेलपत्र, धतूरा, नाग नागिन का जोड़ा और रुद्राक्ष भगवान महामृत्युंजय को अर्पण करने का कार्यक्रम अपना रखा। आज के दिन, सोम प्रदोष के दिन, काशी में महामृत्युंजय पर ये सामग्री चढ़ने पर अनंत गुणा फल की प्राप्ति होती है। आप जैसे कि एक रुद्राक्ष आ रहे हैं, अनंत रुद्राक्ष आने का फल प्राप्त होता है। और देवधाम इसके लिए धन्यवाद का पात्र है कि इसने अपना प्लेटफार्म पर ये सभी व्यवस्था करके आप लोगों के कल्याण कर रहा है। देवधाम आप लोगों का ऐसे कल्याण करे, आप लोग ऐसे आगे बढ़ें। देवधाम के माध्यम से ऐसे ही हर जगह आप लोग प्रत्येक भगवानों पर अलग अलग सामग्री का अर्पण करें, जिससे कि आप लोगों का कल्याण हो और देवधाम आप लोगों का कल्याण करता रहे। हम ब्राह्मण अब काशी के महामृत्युंजय मंदिर में बैठकर आप लोगों के नाम और गोत्र से कल्याण हेतु नाना सामग्री अब अर्पण करने जा रहे हैं। इसमें आप लोग हाथ जोड़ें, हमारे ब्राह्मण देवताओं को प्रणाम करें, क्योंकि यही ब्राह्मण देवता आपके प्रतिनिधि बनकर, आपके स्वरूप बनकर, आप ही बनकर भगवान पर अर्पण करने जा रहे हैं। इसलिए आप ब्राह्मणों को प्रणाम करें और भगवान महामृत्युंजय से प्रार्थना करें कि आप जो सामग्री चढ़ा रहे हैं उस सामग्री का आपको पूर्ण फल प्राप्त हो और आप लोग आगे बढ़ें। ओम स्वस्ति न इंद्रो वृद्धस्रवाः, स्वस्ति नः पूषा विश्ववेदाः, स्वस्ति न तार्क्ष्यो अरिष्टनेमिः, स्वस्ति नो बृहस्पतिर्दधातु, स्वस्ति देशो विनाशाख्या पुण्यकल्याण विद्धिदा विनायकं तां स्वस्तिं कुर्वन्तु नः। मङ्गलतिलकरणम्। ॐ अपवित्रा पवित्रो वा सर्वावस्थाङ्गतो वा यस्मरेत् पुण्डरीकाक्षं ॐ पुण्डरीकाक्षा पुनातो, ॐ पुण्डरीकाक्षा पुनातो, ॐ पुण्डरीकाक्षा पुनातो। ॐ द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि यतो यतः समेहते ततो नो अभयं कुरु सन्नः कुरु प्रजाभ्यो भयन्नः पशुभ्यः सुशान्तिर्भवतु। श्रीमन्महागणाधिपतये नमः। मंगलमूर्तये नमः। गणपतये नमः। गणेश जी को प्रणाम करके अब भगवान महामृत्युंजय को प्रणाम कीजिए और आप लोगों के नाम गोत्र से सामग्री अर्पण शुरू हो जाए। चन्द्रोद्भासितमूर्धजं दुरपते पेयोजपात्रं हस्ताब्देन दधातु दिव्यममलम् आजपगेरुहाम् सूर्येन्द्राग्निविलोचनं करतले पाषाण्डरोत्राङ्कुशां भोजं बिभ्रतमख्ययं पशुपतिं मृत्युञ्जयं स्मरे। मृत्युंजयाय रुद्राय नीलकंठाय शंभवे अमृतेशाय सर्वाय महादेवाय ते नमः। अब भगवान महामृत्युंजय पर आप लोगों के कल्याण हेतु, भगवान मृत्युंजय के प्रसन्नता हेतु अब सामग्रियां का अर्पण किया जा रहा है, जिससे कि आप लोगों का कल्याण हो। आप लोग भगवान महामृत्युंजय को प्रणाम करें और सामग्री अर्पण को दर्शन करते रहें, भगवान महामृत्युंजय का दर्शन करते रहें, ब्राह्मण देवता का दर्शन करते रहें, क्योंकि यही ब्राह्मण देवता आपके प्रतिनिधि बने हैं। ओम विष्णवे नमः। विष्णवे नमः। भारद्वाज गोत्रः दीपक परशुरामन जयमानस्य कल्याणार्थं पंचकनकः फलम एकादश बिलपत्राणि समर्पयामि। वल्लूतला गोत्रः। ऊपर चढ़ाइए, एकदम ऊपर चढ़ाइए, कोई दिक्कत नहीं है, ऊपर चाहिए एकदम, हाँ भले गिर जाए कोई बात नहीं है। वल्लू तला गोत्र रंग मन्नार यजमानस्य कल्याणार्थम 250 ग्रामात् पयः निवेदयामि। बादाव गोत्र प्रियंका ठाकुर यजमानस्य कल्याणार्थम 11 बिलपत्राणि, एकः कनकः फलम 500 ग्रामात् पयः निवेदयामि। कश्यप गोत्र प्रेमचंद्र श्रीनाथ गुप्ता यजमानस्य कल्याणार्थम 11 बिलपत्राणि, 250 ग्रामात् पयः, एकः कनकः फलम 250 ग्रामात् गंगाजलम, 100 ग्रामात् घृतम, 10 ग्रामात् शहदम, 100 ग्रामात् गुलाबजलम, 250 ग्रामात् दधिम, एका पुष्पस्य गुच्छम, एका सपत्निक दागम निवेदयामि। अगस्त गोत्र पांडुरंगी श्रीकांत यजमानस्य कल्याणार्थम एका पुष्पस्य गुच्छम निवेदयामि। कश्यप गोत्र संजीव श्रीवास्तव यजमानस्य कल्याणार्थम 10 ग्रामात् शहदम निवेदयामि। श्रवण नक्षत्र निरूपमा दूरई राज यजमानस्य कल्याणार्थम 11 बिलपत्राणि, 250 ग्रामात् पयः निवेदयामि। सिंगल गोत्र चमनलाल अग्रवाल यजमानस्य कल्याणार्थम 250 ग्रामात् पयः निवेदयामि। कश्यप गोत्र हरीश जमुना प्रसाद यादव यजमानस्य कल्याणार्थम 11 बिलपत्राणि, 250 ग्रामात् पयः, एकः कनकः फलम, 10 ग्रामात् शहदम, एकः पुष्पस्य गुच्छम निवेदयामि। कश्यप गोत्र GD Satish यजमानस्य कल्याणार्थम 11 बिलपत्राणि, 10 ग्रामात् शहदम निवेदयामि। कश्यप गोत्र दीप ज्योति चंदा यजमानस्य कल्याणार्थम 11 बिलपत्राणि समर्पयामि। 11 बिलपत्राणि समर्पयामि। भारद्वाज गोत्र देवांजन देव यजमानस्य कल्याणार्थम 11 बिलपत्राणि, 250 ग्रामात् पयः, 10 ग्रामात् शहदम, 100 ग्रामात् गुलाबजलम, एका पुष्पस्य गुच्छम निवेदयामि। कश्यप गोत्र जूही पटेल यजमानस्य कल्याणार्थम 11 बिलपत्राणि, 250 बिलपत्राणि, 250 ग्रामात् पयः, एका कनकः फलम, 250 ग्रामात् गंगाजलम, 100 ग्रामात् घृतम, 10 ग्रामात् शहदम, 250 ग्रामात् दधिम, एका पुष्पस्य गुच्छम निवेदयामि। शिव गोत्र प्रिया बालन यजमानस्य कल्याणार्थम 500 ग्रामात् पयः निवेदयामि। वशिष्ठ गोत्र पवन कुमार चोटिया यजमानस्य कल्याणार्थम 250 ग्रामात् पयः, एकः कनकः फलम, 10 ग्रामात् शहदम, 250 ग्रामात् दधिम निवेदयामि। कश्यप गोत्र गौरव कुमार यजमानस्य कल्याणार्थम 5 कनकः फलम, 500 ग्रामात् पयः, एकः पुष्पस्य गुच्छम, एकः पुष्पस्य गुच्छम, एकः सपत्निक नागम, 50 ग्रामात् शहदम, 250 ग्रामात् घृतम, 150 बिलपत्राणि, 500 ग्रामात् गंगाजलम, 500 ग्रामात् गंगाजलम, 500 ग्रामात् दधिम, 500 ग्रामात् गुलाबजलम निवेदयामि। नागली गोत्रः अक्षान रेड्डी यजमानस्य कल्याणार्थम 250 ग्रामात् पयः निवेदयामि। कश्यप गोत्रः दिनेश पाल यजमानस्य कल्याणार्थम 250 ग्रामात् पयः निवेदयामि। कश्यप गोत्रः कुमारी निशा नंदेश्वर बंगलकर यजमानस्य कल्याणार्थम 250 ग्रामात्। 250 ग्रामात् पयः निवेदयामि। वाल्मीकि गोत्रः, एक बार चाहिए, वाल्मीकि गोत्रः परमता सुधा जजमानस्य कल्याणार्थम 11 बिलपत्राणि 250 ग्रामात् पयः, एकः कनकः फलं, 7 ग्रामात् घृतं, 10 ग्रामात् शहदं, 250 ग्रामात् दधिं निवेदयामि। पल्लेरु गोत्रः सुनील कुमार रेड्डी जजमानस्य कल्याणार्थम 250 ग्रामात् पयः निवेदयामि। नागस्य गोत्रः स्वराज कुमार मोहंती जजमानस्य कल्याणार्थम 250 ग्रामात् पयः, 10 ग्रामात् शहदं, 250 ग्रामात् दधिं निवेदयामि। कश्यप गोत्रः फ्रांसिस विक्टोरिया जजमानस्य कल्याणार्थम 250 ग्रामात् पयः निवेदयामि। कुरुमिकुला गोत्रः श्रीलता की जजमानस्य कल्याणार्थम 11 बिलपत्राणि 250 ग्रामात् पयः, एकः कनकः फलं, 250 ग्रामात् दधिं निवेदयामि। हरिता गोत्रः लावण्य प्रभाकरण जजमानस्य कल्याणार्थम एकः कनकः फलं निवेदयामि। भरद्वाज गोत्रः अनिकेत दत्ता जजमानस्य कल्याणार्थम 11 बिलपत्राणि एकः कनकः फलं निवेदयामि। हरिदास गोत्रः रविशंकर के are जजमानस्य कल्याणार्थम 11 बिलपत्राणि 250 ग्रामात् पयः, 7 ग्रामात् घृतं, 10 ग्रामात् शहदं निवेदयामि। कनाव गोत्रः श्यामलाल शर्मा जजमानस्य कल्याणार्थम 5 कनकः फलं, 11 बिलपत्राणि 250 ग्रामात् पयः, 250 ग्रामात् गंगाजलं, 7 ग्रामात् घृतं, 10 ग्रामात् शहदं, 250 ग्रामात् दधिं, एका पुष्पस्य गुच्छं निवेदयामि। पैडिपाला गोत्र श्रीनिवास कुमार जी जजमानस्य कल्याणार्थम 11 बिलपत्राणि 11 बिलपत्राणि 250 ग्रामात् पयः, एका कनकफलं, 250 ग्रामात् गंगाजलं, 7 ग्रामात् घृतं, 10 ग्रामात् शहदं, 7 ग्रामात् गुलाबजलं, 250 ग्रामात् दधिं, एका पुष्पस्य गुच्छं निवेदयामि। पदिघेशिला गोत्रः इरुकुल्ला शिव प्रसाद गुप्ता जजमानस्य कल्याणार्थम एकः कनकः फलं निवेदयामि। वशिष्ठ गोत्रः वैष्णवी चोमाला सुभाष जजमानस्य कल्याणार्थम 500 ग्रामात् पयः, एकः सपत्नीक नागम, पयः 500 ग्रामात् एकः सपत्नीक नागम निवेदयामि। पशु पुनेति गोत्रः ठोकला गावस्कर जजमानस्य कल्याणार्थम 250 ग्रामात् पयः, एकः कनकः फलं, 250 ग्रामात् गंगाजलं, 7 ग्रामात् घृतं, 7 ग्रामात् गुलाबजलं, 250 ग्रामात् दधिं, एका पुष्पस्य गुच्छं, एका सपत्नीक नागः, 50 ग्रामात् शहदं, 50 ग्रामात् शहदं, 150 संख्याकान् बिलपत्राणि समर्पयामि। कश्यप गोत्रः शांति प्रिया we जजमानस्य कल्याणार्थम 7 ग्रामात् गुलाबजलं निवेदयामि। कश्यप गोत्रः शांति प्रिया we जजमानस्य कल्याणार्थम 250 ग्रामात् पयः निवेदयामि। अमुक गोत्रः सुब्रह्मण्येश्वर कुक्कल्ला जजमानस्य कल्याणार्थम 11 बिलपत्राणि 250 ग्रामात् गंगाजलं, 7 ग्रामात् घृतं, 10 ग्रामात् शहदं, 250 ग्रामात् दधिं, एका सपत्नीक नागम निवेदयामि। विष्णु गोत्रः लोहित सागर जजमानस्य कल्याणार्थम 11 बिलपत्राणि 250 ग्रामात् पयः 10 ग्रामात् शहदं, एका पुष्पस्य गुच्छं निवेदयामि। कश्यप गोत्रः रिधिमा मेहरा यजमानस्य कल्याणार्थम 11 बिलपत्राणि 250 ग्रामात् पयः, एकः कनकफलं, 250 ग्रामात् गंगाजलं, 7 ग्रामात् घृतं, 10 ग्रामात् शहदं, 7 ग्रामात् गुलाबजलं, 250 ग्रामात् दधिं, एकः पुष्पस्य गुच्छं निवेदयामि। जिंदल गोता अर्पिता यजमानस्य कल्याणार्थम 500 ग्रामात् पयः निवेदयामि। कश्यप गोत्र सुनील विश्वास यजमानस्य कल्याणार्थम 250 ग्रामात् पयः निवेदयामि। वधूलाशा गोत्रः नागभूषणं यजमानस्य कल्याणार्थम 11 बिलपत्राणि, 250 ग्रामात् पयः, 250 ग्रामात् गंगाजलं, 7 ग्रामात् घृतं, 10 ग्रामात् शहदं, 7 ग्रामात् गुलाबजलं, 250 ग्रामात् दधिं, एका पुष्पस्य गुच्छं, एका सपत्निक नागः निवेदयामि। कश्यप गोत्रः मयूर भोईर यजमानस्य कल्याणार्थम 11 बिलपत्राणि, 250 ग्रामात् पयः, एकः कनकफलं, 7 ग्रामात् घृतं, 10 ग्रामात् शहदं, 7 ग्रामात् गुलाबजलं, 250 ग्रामात् दधिं निवेदयामि। मीन गोत्रः अर्षवीर यजमानस्य कल्याणार्थम 11 बिलपत्राणि, 250 ग्रामात् पयः एकः कनकफलं, 250 ग्रामात् गंगाजलं, 10 ग्रामात् शहदं, 7 ग्रामात् गुलाबजलं, 250 ग्रामात् दधिं निवेदयामि। कश्यप गोत्रः विश्वजित वर्मन यजमानस्य कल्याणार्थम एकः कनकफलं निवेदयामि। भारद्वाज गोत्रः वीरेंद्र सिंह गौर यजमानस्य कल्याणार्थम 250 ग्रामात् पयः, 10 ग्रामात् शहदं, 250 ग्रामात् दधिं निवेदयामि। गित कौशिक गोत्रः चंद्रशेखर मिश्रा यजमानस्य कल्याणार्थम 11 बिलपत्राणि, 10 ग्रामात् शहदं, 250 ग्रामात् दधिं, एकः सपत्निक नागः निवेदयामि। नायर गोत्रः अमित यजमानस्य कल्याणार्थम 11 बिलपत्राणि, 250 ग्रामात् पयः, एकः कनकफलं, 250 ग्रामात् गंगाजलं, 7 ग्रामात् घृतं, 10 ग्रामात् शहदं, 7 ग्रामात् गुलाबजलं, 250 ग्रामात् दधिं, एका पुष्पस्य गुच्छं निवेदयामि। भारद्वाज गोत्रः मधुर शर्मा यजमानस्य कल्याणार्थम 11 बिलपत्राणि, 250 ग्रामात् पयः, एकः कनकफलं, 10 ग्रामात् शहदं निवेदयामि। एक एक सामान पर आप लोग समर्पयामि बोल दीजिए। हाँ। कश्यप गोत्रः सागर शर्मा गोलू यजमानस्य कल्याणार्थम 250 ग्रामात् पयः, एकः कनकफलं निवेदयामि। विष्णु गोत्रः संगीता यजमानस्य कल्याणार्थम 250 ग्रामात् पयः निवेदयामि। विष्णु गोत्रः शुभांगिनी अमृता रंजित शेखर यजमानस्य कल्याणार्थम 250 ग्रामात् पयः, एकः कनकफलं निवेदयामि। भारद्वाज गोत्रः मिलिंद पनादिकर यजमानस्य कल्याणार्थम 11 बिलपत्राणि, 250 ग्रामात् पयः निवेदयामि। कश्यप गोत्रः पोरेश चंद्र बोनिया यजमानस्य कल्याणार्थम 10 ग्रामात् शहदं निवेदयामि। कश्यप गोत्रः संजय कुमार तिवारी यजमानस्य कल्याणार्थम 11 बिलपत्राणि, एकः कनकफलं, 7 ग्रामात् घृतं, 10 ग्रामात् शहदं, 250 ग्रामात् दधिं, एकः पुष्पस्य गुच्छं, 100 ग्रामात् 1 लीटर पयः निवेदयामि। कश्यप गोत्रः नेहा जायसवाल यजमानस्य कल्याणार्थम 11 बिलपत्राणि, 250 ग्रामात् पयः, एकः कनकफलं, 10 ग्रामात् शहदं, 250 ग्रामात् दधिं निवेदयामि। भारद्वाज गोत्रः देवांजन देव यजमानस्य कल्याणार्थम 11 बिलपत्राणि, 250 ग्रामात् पयः, 10 ग्रामात् शहदं निवेदयामि। हरित गोत्रः सरस्वती यजमानस्य कल्याणार्थं 500 ग्रामात् पयः निवेदयामि। कश्यप गोत्रा के साई अखिल यजमानस्य कल्याणार्थं 250 ग्रामात् पयः निवेदयामि। नंदी गोत्रा विजय लक्ष्मी यजमानस्य कल्याणार्थं 11 बिलपत्राणि 250 ग्रामात् पयः 10 ग्रामात् सहदं निवेदयामि। सांडिल गोत्रा धनंजय यजमानस्य कल्याणार्थं 11 बिलपत्राणि 250 ग्रामात् पयः 250 ग्रामात् गंगाजलं 7 ग्रामात् घृतं 10 ग्रामात् सहदं 7 ग्रामात् गुलाबजलं 250 ग्रामात् दधिं 250 ग्रामात् दधिं एका पुष्पस्य गुच्छं दधिं एका पुष्पस्य गुच्छं निवेदयामि। कश्यप गोत्रा अथर्व ममता मिस्त्री जयमानस कल्याणार्थं 500 ग्रामात् पयः 250 ग्रामात् गंगाजलं 7 ग्रामात् घृतं 250 ग्रामात् दधिं एका पुष्पस्य गुच्छं समर्पयामि। एका पुष्पस्य गुच्छं समर्पयामि। 50 ग्रामात् सहदं निवेदयामि। सारण गोत्रः रामू राम सारण यजमानस्य कल्याणार्थं 11 बिलपत्राणि 500 ग्रामात् पयः 250 ग्रामात् गंगाजलं समर्पयामि। 7 ग्रामात् घृतं समर्पयामि। 10 ग्रामात् सहदं समर्पयामि। 250 ग्रामात् दधिं समर्पयामि। एकाशपत्निक नागः समर्पयामि। निवेदयामि। कश्यप गोत्रः रमेन कुमार दास जयमानस कल्याणार्थं 11 बिलपत्राणि समर्पयामि। कश्यप गोत्रः विनीत कुमार जयमानस कल्याणार्थं 5 कनकाफलं 11 बिलपत्राणि 250 ग्रामात् दधिं 1,000 ग्रामात् पयः निवेदयामि। 1 लीटर। कौंडिन्य गोत्रः वेंकट शिवा प्रतीक जयमानस कल्याणार्थं 11 कनकाफलं निवेदयामि। कश्यप गोत्रः डीजो यजमानस कल्याणार्थं 250 ग्रामात् दधिं निवेदयामि। अच्युता गोत्रः विराज यजमानस कल्याणार्थं एकः सपत्नीक नागः निवेदयामि। कश्यप गोत्रः रणछोर भाई बावा भाई गाजीपरा यजमानस कल्याणार्थं 250 ग्रामात् गंगाजलं निवेदयामि। कश्यप गोत्रः अमरीश भाई रणछोर भाई गाजीपरा यजमानस कल्याणार्थं 250 ग्रामात् गंगाजलं निवेदयामि। जमदग्नि गोत्रः उत्तरार्धपाद नक्षत्र मीन राशि पूर्णिमा रमेश यजमानस कल्याणार्थं 250 ग्रामात् पयः निवेदयामि। समर्पयामि। कौशिक गोत्रः सौभाग्यवती आरोही सुगंध ठाकुर यजमानस कल्याणार्थं 11 बिलपत्राणि समर्पयामि। 250 ग्रामात् पयः एकः कनकफलं 10 ग्रामात् सहदं निवेदयामि। शिव गोत्रः निधीश एस पिल्लई यजमानस कल्याणार्थं 250 ग्रामात् पयः निवेदयामि। छुआयन गोत्रः इलिना चौधरी युवराज चौधरी यजमानस कल्याणार्थं 11 बिलपत्राणि 11 बिलपत्राणि एकः कनकफलं समर्पयामि। 500 ग्रामात् पयः समर्पयामि। 250 ग्राम गंगाजलं 7 ग्रामात् घृतं 50 ग्रामात् सहदं निवेदयामि। खटकड़ गोत्रः रिंकू ठक्कर यजमानस कल्याणार्थं 11 बिलपत्राणि 250 ग्रामात् पयः निवेदयामि। नागली गोत्रः अक्षान रेड्डी यजमानस कल्याणार्थं 250 ग्रामात् पयः निवेदयामि। सेठ गोत्रः कैलाश चंद्र पंत यजमानस कल्याणार्थं 11 बिलपत्राणि एकः कनकफलं 10 ग्रामात् सहदं 250 ग्रामात् दधिं निवेदयामि। गर्ग गोत्रः मधुकर देवोगावांका यजमानस्य कल्याणार्थं 250 ग्रामात् पयः एकः कनकफलं 250 ग्रामात् गंगाजलं 7 ग्रामात् घृतं समर्पयामि। 50 ग्रामात् सहदम समर्पयामि। 51 संख्याकान् बिलपत्राणि निवेदयामि। समर्पयामि। सांडिल गोत्रः शौविक गन्तैत यजमानस्य कल्याणार्थम 11 बिलपत्राणि 250 ग्रामात् पयः एकः कनकः फलं समर्पयामि। 10 ग्रामात् सहदम 250 ग्रामात् दधिं निवेदयामि। कश्यप गोत्रः डॉक्टर अरूप ज्योति बरुआ यजमानस्य कल्याणार्थम 11 बिलपत्राणि समर्पयामि। एकः कनकः फलं समर्पयामि। 50 ग्रामात् पयः 250 ग्रामात् गंगाजलं 7 ग्रामात् घृतं 10 ग्रामात् सहदम 7 ग्रामात् गुलाबजलं 250 ग्रामात् दधिं एका पुष्पस्य गुच्छं निवेदयामि। समर्पयामि। भारद्वाज गोत्रः सुधा विश्वनाथ जयमानस्य कल्याणार्थं 250 ग्रामात् पयः 10 ग्रामात् सहदं 250 ग्रामात् दधिं निवेदयामि। कश्यप गोत्रः डॉक्टर अरूप ज्योति बरुआ यजमानस्य कल्याणार्थं 11 बिलपत्राणि समर्पयामि। एका कनकफलं समर्पयामि। 50 ग्रामात् पयः 250 ग्रामात् गंगाजलं 7 ग्रामात् घृतं 10 ग्रामात् सहदं 7 ग्रामात् गुलाबजलं 250 ग्रामात् दधिं एका पुष्पस्य गुच्छं निवेदयामि। एका पुष्पस्य गुच्छं निवेदयामि। कश्यप गोत्रः विभा दादाजी जांगड़ी यजमानस्य कल्याणार्थम 11 बिलपत्राणि 11 बिलपत्राणि एका कनका फलं निवेदयामि। सुपल्ला गोत्रः सुकुमार रेड्डी गद्दम यजमानस्य कल्याणार्थम 11 बिलपत्राणि 250 ग्रामात् पयः एका कनका फलं समर्पयामि। 250 ग्रामात् गंगाजलं समर्पयामि। 7 ग्रामात् घृतं 10 ग्रामात् सहदं समर्पयामि। 7 ग्रामात् गुलाबजलं समर्पयामि। 250 ग्रामात् दधिं समर्पयामि। एका पुष्पस्य गुच्छं समर्पयामि। एका पुष्पस्य गुच्छं समर्पयामि। एका सपत्नीक नागः निवेदयामि। समर्पयामि। कश्यप गोत्रः देविका दत्ता मजुमदार यजमानस्य कल्याणार्थं पंच कनका फलं समर्पयामि। 11 बिलपत्राणि समर्पयामि। 250 ग्रामात् पयः 250 ग्रामात् गंगाजलं 7 समर्पयामि। ग्रामात् घृतं समर्पयामि। 10 ग्रामात् सहदं समर्पयामि। 7 ग्रामात् गुलाबजलं 250 ग्रामात् दधिं एका पुष्पस्य गुच्छं एका सपत्नीक नागः निवेदयामि। कश्यप गोत्रः अनुभव मालिक यजमानस्य कल्याणार्थं 10 ग्रामात् सहदं निवेदयामि। कश्यप गोत्रः विष्णुप्रिया अनिकेत यजमानस्य कल्याणार्थं 11 बिलपत्राणि 11 बिलपत्राणि 250 ग्रामात् पयः एकः कनकः फलं 250 ग्रामात् गंगाजलं 7 ग्रामात् घृतं 10 ग्रामात् सहदं 250 ग्रामात् गुलाबजलं निवेदयामि। एरन गोत्रः मुकेश गुप्ता यजमानस्य कल्याणार्थं 11 बिलपत्राणि 250 ग्रामात् पयः एकः कनकः फलं समर्पयामि। 250 ग्रामात् गंगाजलं समर्पयामि। 7 ग्रामात् घृतं समर्पयामि। 10 ग्रामात् सहदं समर्पयामि। 7 ग्रामात् गुलाबजलं समर्पयामि। 250 ग्रामात् दधिं समर्पयामि। द्विपुष्पस्य गुच्छं समर्पयामि। एका सपत्नीक नागः निवेदयामि। 11 रुद्राक्षाणि निवेदयामि। रुद्राक्षं। कश्यप गोत्रः कृष्णा ज्योति बोनिया यजमानस्य कल्याणार्थं 11 बिलपत्राणि निवेदयामि। महर्षि जयंती गोत्रः शुभेन्दु दत्ता यजमानस्य कल्याणार्थं 11 बिलपत्राणि समर्पयामि। 250 ग्रामात् पयः एकः कनकः फलं 250 ग्रामात् गंगाजलं 10 ग्रामात् सहदं 250 ग्रामात् दधिं एका पुष्पस्य गुच्छं निवेदयामि। समर्पयामि। कश्यप गोत्र राजेश मोहन झा यजमान से कल्याणार्थम 11 बिलपत्राणि 250 ग्रामात् पयः एकः कनकः फलम समर्पयामि। 250 ग्रामात् गंगाजलम 7 ग्रामात् घृतम 10 ग्रामात् शहदम 7 ग्रामात् गुलाबजलम 250 ग्रामात् दधिम एकः पुष्पस्य गुच्छम एकः सपत्नीक नागः निवेदयामि। एकः सपत्नीक नागः निवेदयामि। म्यूट करो। महर्षि जयंती गोत्र शुभेन्दु दत्ता महर्षि जयंती गोत्र शुभेन्दु दत्ता जयमानस कल्याणार्थम 11 बिलपत्राणि 250 ग्रामात् पयः एकः कनकः फलम 250 ग्रामात् गंगाजलम 10 ग्रामात् शहदम 250 ग्रामात् दधिम एकः पुष्पस्य गुच्छम निवेदयामि। कश्यप गोत्र राजेश मोहन झा यजमान से कल्याणार्थम 11 बिलपत्राणि 250 ग्रामात् पयः एकः कनकः फलम 250 ग्रामात् गंगाजलम 7 ग्रामात् घृतम 10 ग्रामात् शहदम 7 ग्रामात् गुलाबजलम 250 ग्रामात् दधिम एकः पुष्पस्य गुच्छम समर्पयामि। एका सपत्नीक नागम निवेदयामि। कश्यप गोत्र दिलीप शर्मा यजमान से कल्याणार्थम 11 बिलपत्राणि 250 ग्रामात् गंगाजलम 7 ग्रामात् गुलाबजलम एका पुष्पस्य गुच्छम हाँ समर्पयामि। 50 ग्रामात् शहदम निवेदयामि। 50 ग्रामात् दधिम समर्पयामि। 1,000 ग्रामात् पयः समर्पयामि। 11 कनकः फलम निवेदयामि। कश्यप गोत्र रेखा वेदांत यजमानस्य कल्याणार्थम एकः कनकः फलम निवेदयामि। कश्यप गोत्र अद्वैत जगादीरदार जागीरदार यजमानस्य कल्याणार्थम एकः सपत्नीक नागः निवेदयामि। कश्यप गोत्र अजीत सिंह राजा यजमानस्य कल्याणार्थम 50 ग्रामात् गंगाजलम निवेदयामि। कश्यप गोत्र कुंभ राशि सद्विषा नक्षत्र शुभ्बय्या यजमानस्य कल्याणार्थम 1,000 ग्रामात् पयः निवेदयामि। पैडिपाला गोत्र रामकृष्ण राव यजमानस्य कल्याणार्थम 11 बिलपत्राणि समर्पयामि। 250 ग्रामात् पयः एकः कनकः फलम समर्पयामि। 250 ग्रामात् गंगाजलम समर्पयामि। 7 ग्रामात् घृतम समर्पयामि। 10 ग्रामात् सादम। समर्पयामि। 7 ग्रामात् गुलाब जलम। समर्पयामि। 250 ग्रामात् दधिम। निवेदयामि। एका पुष्पस्य गुच्छम। समर्पयामि। एका सपत्नीक नागः निवेदयामि। बथुरा गोत्रः श्रीमती विजय शंकर जी मानस कल्याणार्थम एकः कनक फलम 500 ग्रामात् पयः 7 ग्रामात् गुलाब जलम 2 पुष्पस्य गुच्छम एकः सपत्नीक नागः 50 ग्रामात् मधुम 250 ग्रामात् घृतम 250 ग्रामात् घृतम 500 ग्रामात् गंगा जलम 500 ग्रामात् दधिम समर्पयामि। 11 रुद्राक्षम निवेदयामि। कश्यप गोत्र उत्तरा भाद्रपद नक्षत्र श्रीमान संजीव कट्टरमल जयमानस कल्याणार्थम 500 ग्रामात् पयः 7 ग्रामात् घृतम समर्पयामि। 250 ग्रामात् दधिम समर्पयामि। 50 ग्रामात् सहदम समर्पयामि। भारद्वाज गोत्र अश्विनी नक्षत्र मेष राशि सत्यनारायण जयमानस कल्याणार्थम 250 ग्रामात् पयः निवेदयामि। कश्यप गोत्र वृषाली मनोज कलोरी जयमानस कल्याणार्थम 11 बिलपत्राणि समर्पयामि। 250 ग्रामात् पयः समर्पयामि। एकः कनक फलम समर्पयामि। 10 ग्रामात् सहदम समर्पयामि। कश्यप गोत्र प्रभात सिंह जयमानस कल्याणार्थम 11 बिलपत्राणि समर्पयामि। 250 ग्रामात् पयः एकः कनक फलम समर्पयामि। 250 ग्रामात् गंगा जलम 7 ग्रामात् घृतम 10 ग्रामात् सहदम 7 ग्रामात् गुलाब जलम 250 ग्रामात् दधिम एकः पुष्पस्य गुच्छम निवेदयामि। अरोरा गोत्रः हरमन अरोरा जजमानस कल्याणार्थम 11 बिलपत्राणि समर्पयामि। अलिमन गोत्रः चिरंतन दास जजमानस कल्याणार्थम 11 बिलपत्राणि 250 ग्रामात् पयः 250 ग्रामात् गंगाजलम 10 ग्रामात् सहदम 250 ग्रामात् दधिम एका पुष्पस्य गुच्छम निवेदयामि। सांडिल गोत्रः अभिजित अभिजित समानता जजमानस कल्याणार्थम 250 ग्रामात् पयः 10 ग्रामात् सहदम 250 ग्रामात् दधिम निवेदयामि। वज्रदंता गोत्रः सरला की ई जजमानस कल्याणार्थम 11 बिलपत्राणि 250 ग्रामात् पयः एकः कनक फलम 250 ग्रामात् गंगाजलम 7 ग्रामात् घृतम 7 ग्रामात् घृतम 10 ग्रामात् सहदम 7 ग्रामात् गुलाबजलम एका पुष्पस्य गुच्छम निवेदयामि। हरिवंशी गोत्रः राधिका जजमानस कल्याणार्थम 11 बिलपत्राणि 250 ग्रामात् पयः एकः कनक फलम 250 ग्रामात् गंगाजलम 7 ग्रामात् सहदम 7 ग्रामात् घृतम 10 ग्रामात् सहदम 7 ग्रामात् गुलाबजलम 250 ग्रामात् दधिम एका पुष्पस्य गुच्छम एका सपत्नीक नागः निवेदयामि। भारद्वाज गोत्राभिषेक रावत जजमानस कल्याणार्थम 11 बिलपत्राणि 250 ग्रामात् पयः एका कनका फलम समर्पयामि। 250 ग्रामात् गंगाजलम समर्पयामि। 7 ग्रामात् घृतम समर्पयामि। 10 ग्रामात् सहदम समर्पयामि। 7 ग्रामात् गुलाबजलम समर्पयामि। 250 ग्रामात् दधिम समर्पयामि। एका पुष्पस्य गुच्छम समर्पयामि। एका सपत्नीक नागः निवेदयामि। कश्यप गोत्रः सरस्वती चौधरी जजमानस कल्याणार्थम 250 ग्रामात् पयः निवेदयामि। कश्यप गोत्रः विजयंत पटेल जजमानस कल्याणार्थम 11 बिलपत्राणि समर्पयामि। 250 ग्रामात् पयः समर्पयामि। 10 ग्रामात् सहदम 10 ग्रामात् सहदम 7 ग्रामात् गुलाब जलम निवेदयामि। कश्यप गोत्र स्वस्तिका सिंह जयमानस्य कल्याणार्थम 7 ग्रामात् गुलाब जलम निवेदयामि। भारद्वाज गोत्र आशुतोष मिश्रा जजमानस्य कल्याणार्थम 11 बिलपत्राणि 250 ग्रामात् पयः 250 ग्रामात् दधिं निवेदयामि। पैडिपाला गोत्र नंदीपाति कुमारा सुब्रह्मण्यम शिवा श्रीनिवासन जयमानस कल्याणार्थम 250 ग्रामात् पयः 10 ग्रामात् सहदम निवेदयामि। कश्यप गोत्र स्नेहा त्रिखा जयमानस कल्याणार्थम 11 बिलपत्राणि 250 ग्रामात् गंगाजलं निवेदयामि। गंगाजलं। कश्यप गोत्र लैचिमी परसौरमीन सिंडी जयमानस कल्याणार्थम 11 बिलपत्राणि 250 ग्रामात् पयः एकः कनकफलं 250 ग्रामात् गंगाजलं 7 ग्रामात् घृतं 10 ग्रामात् सहदम निवेदयामि। 7 ग्रामात् गुलाबजलं समर्पयामि। 250 ग्रामात् दधिं समर्पयामि। एकः पुष्पस्य गुच्छं समर्पयामि। एकः सपत्नीक नागः निवेदयामि। कश्यप गोत्रः सोहिनी चटर्जी जयमानस कल्याणार्थम 11 बिलपत्राणि समर्पयामि। 11 बिलपत्राणि समर्पयामि। 250 ग्रामात् पयः 250 ग्रामात् गंगाजलं निवेदयामि। कश्यप गोत्रः रेजिबा पोटंगड़ी माय मग्गत पोटंगड़ी मायलग्गत जजमानस कल्याणार्थम 11 बिलपत्राणि समर्पयामि। 250 ग्रामात् दधिं निवेदयामि। कश्यप गोत्र गौरांग ज्योति गोगोई जजमानस कल्याणार्थम 11 बिलपत्राणि 250 ग्रामात् पयः पयः समर्पयामि। एकः कनकाफलं 250 ग्रामात् गंगाजलं 7 ग्रामात् घृतं 10 ग्रामात् सहदं 7 ग्रामात् गुलाबजलं 250 ग्रामात् दधिं एकः पुष्पस्य गुच्छं निवेदयामि। कौशिक मुनि गोत्रः उम्मडी शेट्टी मुरली मोहन जयमानस कल्याणार्थम 250 ग्रामात् पयः निवेदयामि। पौनाश गोत्रः नीरव हरीश कुमार दवे जयमानस कल्याणार्थम 11 बिलपत्राणि एकः कनकफलं 500 ग्रामात् पयः 250 ग्रामात् गंगाजलं 7 ग्रामात् गुलाबजलं 250 ग्रामात् दधिं एकः पुष्पस्य गुच्छं निवेदयामि। कश्यप गोत्रः अक्षय एकनाथ सांगली जयमानस कल्याणार्थम 250 ग्रामात् गंगाजलं निवेदयामि। विष्णु गोत्रः चिन्मयी TL जयमानस कल्याणार्थम 7 ग्रामात् घृतं 250 ग्रामात् दधिं एकः पुष्पस्य गुच्छं एकः सपत्नीक नागः 50 ग्रामात् सहदम 51 संख्याकान बिलपत्राणि 51 संख्याकान 500 ग्रामात् दधिं गंगाजलं 50 ग्राम सहस्र ग्रामात् पयः निवेदयामि। सिंघल गोत्रः नरेश कुमार जयमानस कल्याणार्थम 11 बिलपत्राणि समर्पयामि। कश्यप गोत्रः स्वस्तिका सिंह जयमानस कल्याणार्थम 250 ग्रामात् पयः निवेदयामि। अमुक गोत्रः शिशिर जयमानस कल्याणार्थम 11 बिलपत्राणि समर्पयामि। कश्यप गोत्रः सौम्य कांता लेंका जयमानस कल्याणार्थम 250 ग्रामात् पयः 7 ग्रामात् सहदम निवेदयामि। भारद्वाज गोत्रः प्रणोति ब्रह्मभट्ट यजमानस कल्याणार्थम 11 बिलपत्राणि 250 ग्रामात् पयः एकः कनकफलं निवेदयामि। अमुक गोत्रः अनिल कुमार we यजमानस कल्याणार्थम 11 बिलपत्राणि समर्पयामि। अमुक गोत्रः बाबालाल यजमानस कल्याणार्थम 11 बिलपत्राणि समर्पयामि। कुश गोत्रः श्वेता मनोज पांडे यजमानस कल्याणार्थम। 250 ग्रामात् पयः निवेदयामि। आज देवधाम द्वारा माघ मास के सोमवती प्रदोष महापर्व पर आप लोगों के कल्याण हेतु देवधाम ने ये सारी सामग्री को भगवान महामृत्युंजय के प्रसन्नता हेतु समर्पण का कार्यक्रम रखा। इसके अंतर्गत हम ब्राह्मण लोग आप लोगों के नाम गोत्र से यथाशक्ति कोशिश किए कि आपका जो मात्रा है वो मात्रा हम लोग चढ़ावें, लेकिन हमारे पास नाप का कोई साधन नहीं है। लोटा गिलास कटोरी से चढ़ा रहे हैं तो हो सकता है कि कुछ संख्या में कमी रह जाए या कहीं ज़्यादा भी हो जाए। इसलिए हमारे पास जो भी सामग्री बची है, क्योंकि जितना सामग्री था उतना सामग्री आया है, और जो सामग्री बची है सब आप लोगों के नाम से हम लोग भगवान महामृत्युंजय पर अर्पण कर रहे हैं कि जिसकी जो सामग्री कमी रह गई हो भगवान महामृत्युंजय कृपा से वह सामग्री पूर्ण हो जाए और आप लोगों का कल्याण हो। ओम पायः पृथिव्यां पयो पयो दिव्यान्तरिक्षे पयोधाः पयस्वदेः प्रदिशः सन्तु मह्यम्। अकारिकर्णिनोरसवाजिनः दुरभिनो मुखाकरत्वण आयु गोखितारिखत। ओम घृतं मिमिचे घृतं त्यजो निघृते धृतो घृतं वस्य धाम अनुगधमावह मातैर्व स्वाहा घृतं घृतमवक्षि हव्यं मधुपातारितायते मधुक्षरन्ति सिन्धवः माध्वेन सन्तोखदे मधुनक्तमुतो खसो मधुमत्पार्थिवगों रजः मधुदौरस्तु नः पिता मधुमान वनस्पतिर्मधुमामसु सोर्जः माध्वीर्गावो भवन्तु नः। नागेन्द्रहाराय त्रिलोचनाय भस्माङ्गरागाय महेश्वराय नित्याय शोद्धाय दिगम्बराय तस्मै मकाराय नमः शिवाय। शिवाय गौरे मंदाकिनी सलिलचन्दन चर्चिताय नन्देश्वर प्रमथनाथ महेश्वराय नितारपुष्पबहुपुष्पसुपूजिताय तस्मै मकाराय नमः शिवाय। शिवाय गौरे वदनाब्जवृन्द सूर्याय दक्षध्वरनाशकाय श्रीनीलकण्ठाय वृषध्वजाय तस्मै वकाराय नमः शिवाय। यक्षस्वरूपाय जटाधराय पिनाकहस्ताय सनातनाय दिव्याय देवाय दिगम्बराय तस्मै यकाराय नमः शिवाय। पञ्चाक्षरमिदं पुण्यं पठे शिवसन्निधौ शिवलोकमवाप्नोति शिवेन सह मोदते। पार्वती पते हर हर महादेव। आज हमारे काशी के बुद्धादि विद्वान आप लोगों के नाम और गोत्र से आप लोगों के कल्याण हेतु देवधाम के माध्यम से आज भगवान महामृत्युंजय पर दूध, दही, घी, मधु, गंगाजल, गुलाब जल, फूलों की टोकरी, नाग नागिन का जोड़ा, बिलपत्र, धतूरा जिसको कनक फल कहते हैं, और रुद्राक्ष अर्पण किया गया, जिससे आप लोगों का कल्याण हो। अब हमारे ब्राह्मण आप लोग को आशीर्वाद दे रहे हैं। आप लोग भगवान महामृत्युंजय को ध्यान करें, हमारे ब्राह्मणों को प्रणाम करें और आशीर्वाद ग्रहण करें। और पुनस्त्वा द्वितीया रुद्रा बसवः समेन्धतां पुनर्ब्रह्माणो वसुने दजन्यैः धृतेन त्वां दान्मा वर्धय स्वादत्या सन्तो जजमानस्य कामाः सन्तो पुरुषा सन्तो मनोरथाः शत्रूणां बुद्धिना सन्तो मित्राणां उदयस्तव। पार्वती पतये हर हर महादेव। भगवान महामृत्युंजय आप लोगों का कल्याण करें। ऐसे ही आप लोग देवधाम के माध्यम से पूजा कराते रहें। यही नहीं, हर तीर्थ क्षेत्र में देवधाम का पूजन होता है। आज जैसे कि रामेश्वरम हुआ, महाकाल हुआ, अयोध्या हुआ, कलकत्ता हुआ, इलाहाबाद हुआ, प्रयागराज हुआ। आज संगम चल रहा है, संगम पर हमारी तमाम पूजाएं हो रही है देवधाम के माध्यम से। आप लोग पुण्य के भागी बने, देवधाम के माध्यम से जुटे, पूजा करावें, आगे बढ़ें। हम ब्राह्मण यही महामृत्युंजय से प्रार्थना करते हैं। ओम विष्णवे नमः, ओम विष्णवे नमः, ओम विष्णवे नमः, ओम शाम्ब सदा शिवाय नमः, ओम शाम्ब सदा शिवाय नमः, ओम शाम्ब सदा शिवाय नमः।